अस्य श्रीनारायणहृदयस्तोत्रमन्त्रस्य भार्गवऋषिः अनुष्ठुप्छन्दः श्रीलक्ष्मीनारायणो देवता। श्रीलक्ष्मीनारायणप्रीत्यर्थे जपे विनियोगः। उदादित्यसङ्गाक्षं पीतवाससमुच्चतं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरि। ॐ नमो भगवते नारायण इति मन्त्रजपेत्। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वनारायणः साक्षर्नारायण नमोऽस्तुते। नारायणादविधिर्जातो जातो नारायणच्छिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः साक्षन्नारायण नमोऽस्तुते। नारायण उपास्यः स्यादः गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वनारायणः शुद्धो नारायण नमोऽस्तुते। नारायण स्वमेवासि नारायण हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः त्वदाज्ञानं शिरसां धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भावकृद्भावबोधकः भावकृद्भावभूतस्वं मम सौख्यप्रदो भव। तन्मायामोहितं विश्वं त्वयैव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणे त्वमेवैतां पुरस्कृत्यं मम कामदा समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तत्सिद्धिदो भवेत् सद्यः सर्वथा सर्वदा विभो। पापिनामहेकाज्ञो दयालूनां त्वमग्रणी दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये त्वयाप्यहं न सृष्टश्चेन्न स्यात्तव दयालुता अमयो वा न सृष्टश्चेदोषध्यस्रथोदयः पापसङ्गपरिक्रान्तः पापात्मा पापरूप्रधुक् त्वदन्यः कोत्र पापेभ्यस्त्राता मे जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या च गुरुस्त्वमेव सर्वं मम देवदेव। प्रार्थनादशकं चैव मूलष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विनाशकृत् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुधयति सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः संकलितकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदं जपेत् पुनर्नारायणं हृदं सम्पुष्टीकरणं जपेत्। एवं मध्ये द्विवारेण जपे लक्ष्मीहृदं हि तत् लक्ष्मीहृदयकं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्याद्देतत् संकलितं शुभं स सर्वकाममाप्नोति आदिव्याधिभयं हरेत्। गौप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शासमुक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधिः तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधिः। यत्रेतत् पुस्तकं तिष्ठे लक्ष्मीनारायणात्मकं भूतप्रेतपिशाचांश्च वेतालन्नाश्रयेत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधिः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधिः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्ववित्। नारायणहृदयं नित्यं नारायणं नमोऽस्तुते नारायणहृदं नित्यं नारायण नमोऽस्तुते।
नारायण हृदयं नित्यं नारायण नमोऽस्तु ते। इति श्रीलक्ष्मीनारायणहृदयस्तोत्रसम्पूर्णम्।